श्रीगुरुभ्यो नमः। श्रीराजराजेश्वरी अष्टकम्। श्रीचक्राख्यसुरम्यदिव्यनगरे चिन्तामणिमन्दिरे मध्ये हैममहार्घरत्नखचिते सिंहासने संस्थिताम् श्रीमत्पञ्चदशाक्षरान्वितमनोः सौभाग्यविद्येश्वरीं देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं रत्नालङ्कृतहेमचन्द्रमकुटां सर्वाङ्गभूषोज्ज्वलां बिम्बोष्टीं दरहासदीप्तवदनां नीलालकां सुस्तनीं मीनाक्षीं शिवसुन्दरीं सुवसनां विद्युन्निभां चिन्मयीं देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं चिद्रूपां भुवनेश्वरीं भगवतीं श्रीकृष्णमायां शिवां गौरीं मङ्गलरूपिणीं श्रितहितां पूजार्हपादाम्बुजां भक्तानुग्रहकातरां शुभकरीं सौन्दर्यरत्नाकरीं देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं दुर्गां दुर्गतिनाशिनीं सकलसत्सौभाग्यसम्पत्प्रदां पञ्चप्रेतवरासनां त्रिभुवनाराध्यां सदा यवनां श्रीकृष्णप्रियसोदरीं त्रिनयनां नन्दात्मजां सुप्रभां देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं मोहान्धं कृतकर्ममार्गपथिकं देहात्मभावान्वितं नानायोनिसहस्रजन्ममरणश्रान्तं जडं पापिनं दीनं मां शरणागतं करुणया त्रातुं समर्थां मुदा देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं योगज्ञानतपःसमाधिनिरताः पश्यन्ति दिव्येक्षणैः यां सर्वत्र वशीकृतेन मनसा ज्योतिर्मयीं चिन्मयीं तामस्मादृशजीवरक्षणजनां कारुण्यपूर्णेक्षणां देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं गर्भे जाठरपावके प्रतिपदं चिन्ताकृशानौ गृहे मोहाग्नौ हृदि कामनाहुतवहे तापत्रयात्मानले दग्धं मां सहजस्वभावकृपया पातुं जगन्मोहिनीं देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीं भावानन्दविनिर्मिताश्रममहाक्षेत्रात्मसञ्चारिणीं नित्यार्चादिमहान्नदानविभवैस्तुष्टान्तरङ्गालयां कृष्णाराधकविश्वनाथहृदयाराध्यां जगन्मातरं देवीं नौमि सदा मदीयजननीं श्रीराजराजेश्वरीम् इति श्रीराजराजेश्वरी अष्टकं सम्पूर्णं शुभम्।